कटाक्षशतकं मोहान्धकारनिवहं विनिहन्तु मीडे मूकात्मनामपि महाकवितावदान्यान् श्रीकाञ्चीदेशशिशिरी कृतिजागरूकान् एकाम्रनाथ तरुणी करुणावलोकान् मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षिकल्पितजगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्थराणां तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि खेलति कटाक्षनिरीक्षणानां कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीयमृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरु वीक्षितेन साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषितभीमचेताः कामाक्षि पाण्डवचमूरिव तावकीना कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः अस्तं क्षणान्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानयतां प्रकाशं कालान्धकारसुषमां कलयन् दिगन्ते कामाक्षि कोमलकटाक्षनिशागमस्ते ताटङ्कमौक्तिकरुचाङ्कुरदन्तकान्तिः कारुण्यहस्तिपशिखामणिनाधिरूढः उन्मूलयत्वशुभपादपमस्मदीयं कामाक्षि तावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताटङ्करत्नमणितजल्लवपल्लवरुचिः कारुण्यनामविकिरन्मकरन्दजालं कामाक्षिराजति कटाक्षसुरद्रुमस्ते सूर्याश्रयप्रणयिनी मणिकुण्डलांशु लौहित्यकोकनदकाननमाननीया यान्ती तव स्मरहराननकान्तिसिन्धुं कामाक्षिराजति कटाक्षकलिन्दकन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलासकलापुरन्ध्री सध्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमनयोरिदमैकमत्यम् यान्ति सदैव मरुतामनुकूलभावम् भ्रूवल्लिशक्रधनुरुल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गितनीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्भसि स्मितमयेतपनात्मजेव गङ्गाधरो रसि नवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षिराजति कटाक्षरुचिच्छटाते संस्कारतः किमपि कन्दलितान् रसज्ञ केदारसीम्नि सुधियामुपभोगयोग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि कन्दलयतु त्वदपाङ्गमेधः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूश्रुतिपथाक्रमजागरूकः कैवल्यमेव किमु कल्पयते न तानां
कामाक्षि चित्रमपि ते करुणाकटाक्षः सञ्जीवने जननि च्यूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भने च ममताग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते नीलोऽपि रागमधिकं जनयन् पुरारेः लोलापि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु त्वयि मयि त्वदपाङ्गपादः कामद्रुहो हृदययन्त्रनजागरूका कामाक्षि चञ्चलदृगञ्चलमेखला ते आश्चर्यमम्ब भजतां झटिति स्वकीय सम्पर्क एव विधुनोति समस्तबन्धान् कुण्ठीकरोतु विपदं मम कुञ्चितभ्रू चापाञ्चितश्रितविदेहभवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्भसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवलदृष्टिपातम् माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसारविन्ध्यगिरिकुण्डनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेश्चुलकीकरोति कामाक्षि वीक्षणविजृम्भणकुम्भजन्मा पीयूषवर्षशिशिरास्फुटदुत्पलश्री मैत्री निसर्गमधुराकृततारकाप्तिः कामाक्षि संश्रितवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवति त्वदपाङ्गमाला अम्बस्मरप्रतिभटस्य वपुर्मनोज्ञम् अम्भोजकाननमिवाञ्छितकण्टकाभं भृङ्गीव चुम्बति सदैव सपक्षपात कामाक्षि कोमलरुचिस्त्वदपाङ्गमाला केशप्रभापटलनीलवितानजाले कामाक्षि कुण्डलमनिच्छविदीपशोभे कम्रे कटाक्षरुचिरङ्गतले कृपाख्य शैलूषकी नटते शङ्करवल्लभेते अत्यन्तशीतलमतन्द्रयतु क्षणार्धम् अस्तोकविभ्रममनङ्गविलासकन्दम् अल्पस्मितादृतमपारकृपाप्रवाहम् अक्षिप्ररोहमचिरान्मयि कामकोटी मन्दाक्षरागतरलीकृतिपारतन्त्र्यात् कामाक्षि मन्थरतरां त्वदपाङ्गतोलाम् आरुह्य मन्दमतिकौतुकशालिचक्षुः आनन्दमेति मुहुरर्ध शशाङ्कमौलेः त्र्यम्बकं त्रिपुरसुन्दरिहर्म्यभूमिः अङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षणभूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः भ्रूवल्लरी वशकरी भुवनानि गोहं रूपं त्रिलोकनयनामृतमम्ब तेषां कामाक्षि येषु तव वीक्षणपारतन्त्री माहेश्वरं झटिति मानसमीनमम्ब कामाक्षि धैर्यजलधौ नितरां निमग्नं जालेन शृङ्गलयति त्वदपाङ्गनाम्ना
विस्तारितेन विषमायुधदाशकोऽसौ उन्मथ्यबोधकमलाकरमम्बजाड्य स्तम्भे रमं मम मनो विपिने भ्रमन्तं कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावक कटाक्षमहाङ्कुशेन उद्वेल्लितस्तबकितैः ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरमनुग्रहकेसरीन्द्रः स्नेहादृतां विदलितोत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतु कामः मानोद्धतो मकरकेतुरसौ धुनीते कामाक्षि तावक कटाक्षकृपानवल्लीं श्रौतीं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्ब कथमस्थिरतां च धत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितो यतमानमेव नीलोत्पलं निजसमीपनिवासलोलं प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किं नु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुस्तबकितस्मितफेनराशौ कामाक्षि वक्त्ररुचिसञ्जयवारिराशौ आनन्दति त्रिपुरमर्दननेत्रलक्ष्मीः आलम्ब्य देवि तव मन्दमपाङ्गसेतुम् श्यामा तव त्रिपुरसुन्दरिलोचनश्रीः कामाक्षि कन्दलितमेदुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा चकोरैः कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वम् अन्यत्रिनेत्रसुलभं तु हि नाद्रिकन्ये धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षि नेत्ररुचिनीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरम्भलेशसमये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयंवरणमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमधः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसाद साहाय्यकेन विचरन्नपवर्गमार्गे संसारपङ्कनिचयेन पतत्यमुं ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम् कामाक्षि सन्ततमसौ हरिनीलरत्न स्तम्भे कटाक्षरुचिपुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैर्मम चित्तहस्ति स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रम् कामाक्षि कार्ष्ण्यमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहमनञ्जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति
मन्दस्मितस्तबकितं मणिकुण्डलांशु स्तोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षिराजतिकटाक्षरुचेः कदम्बम् उद्यानमम्ब करुणाहरिणेक्षणायाः कामाक्षितावककटाक्षमहेन्द्रनील सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सवतरङ्गितदीपमाला मातक्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षिकर्मतिमिरोत्करभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेमापगापयसि मञ्जनमारचय्य युक्तस्मितांशुकृतभस्मविलेपनेन कामाक्षिकुण्डलमणिद्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारसकिङ्कराय कामाक्षिकन्दलितविभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकालिकृततोरणमाल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन्ति चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमनामदनातुरासौ कामाक्षिदृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेव व्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालिताङ्गलरुचा शशिशेखरस्य कामाक्षिकान्तिसरसीं त्वदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनखेलनाय।